श्रीमद्वाल्मीकिरामायणं युद्धकाण्डं प्रथमः सर्गः श्रुत्वा हनुमतो वाक्यं यदावदभिभाषितं रामः प्रीतिसमायुक्तो वाक्यमुत्तरम् अब्रवीत् कृतं हनुमता कार्यं सुमहद्भाविं दुर्लभम् मनसापि यदन्येन न शक्यं धरणीतलं नहि न हि तं परिपश्यामि यस्तरेत महोदधिम् अन्यत्र गरुडाद्वायोरन्यत्र च हनुमतः देवतानाव अवयक्षाणम् गन्धर्वो रगरक्षसाम् अप्रदृश्यां पुरीं लङ्कां रावणेन सुरक्षितां परिवृष्टसत्वमाश्रित्य जीवन् को नाम निष्क्रमेत् को को विशेत् सुधारागर्शां राक्षसैष्य सुरक्षितां यो वीर्य बलव बलसम्पन्नो न सम स्यात् धनु धनुमतः भृत्यका भृत्यकार्यं हनुमतः सुग्रीवस्य कृतं महत् एवं विधाय स्व स्वबलं सदृशं विक्रमस्य च यो हि भृत्यो नियुक्त सन्भ सन्भर्त्रा कर्मणि दुष्करे कुर्यात् धनुराग अत कुर्याद कुर्यादनुरागेण तमाहुः पुरुष पुरुषोत्तमम् योनियुक्तः परं कार्यं न कुर्यान् नृपतेः प्रियं मृत्यो युक्तः समर्थश्च मध्यमं नरं नियुक्तो नृपतेः कार्यं न कुर्याद्य समाहितः मृत्यो नियुक्तेन कृतं कृत्यं हनुमता न चा न चात्मा लघुतां तोषितः अहं च रघुवंशश्च लघुमनश्च लक्ष्मणश्च महाबलः अहं च रघुवंशस्य लक्ष्मणश्च महाबलः वैदेह्यदर्शनेनाद्य धर्मतः परिरक्षिताः इदं तु मम दीनस्य मनोभूयः प्रकर्षति यदिहास्य प्रिया ज्ञातुर्नकुर् नकुर् नकुर्मि सदृशं प्रियम्

उपागतं ध्यात्वा पुनरु पुनरुवाचेदं वचनं रघुसत्तमः हरिनामीश्वरस्यापि सुग्रीवस्योपशृण्वतः सर्वथा सुकृतं तावत् सीताया परिमार्गणं सागरं तु समासाद्य पुनर्नष्टं मनो मम कथं नाम समुद्रस्य दुष्पारस्य महाम्बसः हरयो दक्षिणं पारं गमिष्यन्ति

यद्यतेशत तुम वृत्तांतो वैदेह्य गदितो गतितो मम समुद्र पारगम अनेहरीनाम किमि वोतरं नित्यक्वा शोक संब्रांतो राम शत्रुनिबर निबरहनह अनुमंतम महाबाहुस्ततो ध्यानुपागतम इत्याशेष श्रीमद् रामायने वाल्मीकिये आदिकाव्ये युद्धकाण्डे प्रथमः सर्गः